ओम मणित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र द्विरुक्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे सर्वादौ वयं तत्र नाम कर्मधारय वदुत्तरेषु इति यः नियमः आरब्धः पठितुं तस्य किं प्रयोजनं भवति इत्येतस्मिन् विषये वयं तत्र पठितवन्तः। तत्र वार्तिकम् एव एकं पठितं यत्र प्रयोजनानि उक्तानि भवन्ति। प्रयोजनं सुब्लोप क्षन्तव्यः। प्रयोजनं सुब्लोप पुंवद्भावान्तोदात्तत्वानि। सुब्लोपः पुंवद्भावः अन्तोदात्तत्वं च इमानि प्रयोजनानि तत्र भवन्ति। इतः परं पठ्यमानेषु विधिषु कर्मधारयवद्भावातिदेशस्य। तदनन्तरं प्रकारे गुणवचनस्य इति सूत्रमस्माभिः पठितं। सादृश्ये द्योत्ये गुणवचनस्य द्वे स्तः कर्मधारयवत् इति तत्र सूत्रस्य अर्थः मूले एव यः उक्तः सः अस्माभिः पठितः। ततः तत्र वार्तिकम् अस्माभिः पठितं। ततः पूर्वं उदाहरणानि नाम प्रकारे गुणवचनस्य इत्यस्य उदाहरणानि अस्माभिः कानिचन तत्र दृष्टानि। तत्र कर्मधारयवदुत्तरेषु आदौ तु यस्य अधिकारः अत्र भवति इत्युक्तमेव। तदनन्तरं पूर्वभागस्य पुंवद्भावः भवति, समासस्य इति सूत्रेण च अन्तोदात्तत्वं भवति पटुपट्वी इत्यस्मिन् उदाहरणे इति भावः। तद्रूपम् अस्माभिः साधितं। ततश्च पटुपटुः इत्यपि उदाहरणम् अस्माभिः साधितम्। अनयोः द्वयोः अर्थः अपि दृष्टः, यतः प्रकारवचनं तत्र सादृश्यार्थे प्रयुक्तम् इत्युक्तं खलु। अतः पटुसदृशः, पूर्णतया पटुः न पटुसदृशः, ईषत्पटुः इति वा तत्र अर्थः अवगन्तुं शक्यः। स च अर्थः अस्माभिः दृष्टः एव। ततः तत्र नाम प्रकृते कीदृशगुणवचनाः अत्र शब्दाः ग्राह्याः तद्विषये मूले एव उक्तं। गुणोपसर्जनद्रव्यवाचिनः केवलगुणवाचिनश्च इह गृह्यन्ते इति तस्य उदाहरणमपि दत्तं। शुक्लशुक्लं रूपं शुक्लशुक्लः पटः इति एतावत् पठित्वा ततः परम् अस्माभिः तत्र वार्तिकमेकं पठितम्। आनुपूर्व्ये द्वे वाच्ये इति। आनुपूर्व्यं यदा क्वापि विवक्षितं भवति तदापि शब्दस्य द्वित्वं वक्तव्यम् इति। मूले मूले स्थूलः इति तत्र उदाहरणं पठितम्। तदनन्तरं वार्तिकम् अग्रिमं पठितम् अस्माभिः। सम्भ्रमेण प्रवृत्तौ यथेष्टम् अनेकधा प्रयोगः न्यायसिद्धः इति। एवं खलु, नाम यत्र सम्भ्रमेण प्रवृत्तिः भवति तत्र अनेकधा प्रयोगः अपि दृश्यते। वारद्वयमेव नाम द्वित्वपूर्वकम् एव प्रयोगः तत्र भवतु इति नास्ति, यतः लोके तथा दृश्यते। न्यायसिद्धः अर्थात् लोकन्यायसिद्धः इति भावः। अतः सर्पः बुद्ध्यस्व बुद्ध्यस्व इत्यपि भवति। सर्पः बुद्ध्यस्व इत्येवमपि भवति इति पठितं। तदनन्तरं क्रियासमविहारे च इति वार्तिकम् अस्माभिः पठितम्।
लुनीः लुनीः इत्येवं लुनाति इति तत्र अस्माभिः उदाहरणं पठितम्। एतद् वार्तिके अस्माकं विमर्शः प्रचलति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। लूञ्छेदने अस्मात् क्रियासमविहारे लोट् लोटौ हिस्वौवाचतत्वमोः इति लोट् तस्य हि इत्यादेशः श्नाविकरणः। लुनीः इत्यस्य अनेन द्विर्वचनं यथा विध्यनुप्रयोगः पूर्वस्मिन् नित्यनुप्रयोगः तस्मान् लडादयः अतिशयेन पुनर्वालवनं लुनीहीत्यस्य द्विरुक्तस्य अर्थः। इति तत्र पठितम्। तदनन्तरम् एककर्तृकं लवनम् अनुप्रयोगस्य अर्थः, नाम अनुप्रयुक्तस्य क्रियापदस्य तु एककर्तृकत्वं भवति। एककर्तृकं लवनं तत्र तया क्रियया ज्ञायते इति भावः। इति एतावान् विषयः मूलसम्बद्धः व्याख्यासम्बद्धश्च अस्माभिः गते पाठे तत्र पठितः। अयञ्च वैयाकरणसिद्धान्तकौमुद्याः द्विरुक्तप्रकरणस्यास्य चतुर्थः पाठः अस्माकं क्रमे सम्पन्नः आसीत्। अधुना तावत् द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः अग्रे भवति, तत्र आरब्धः। सम्यक्। तत्र पञ्चमे पाठे तदेव, नाम क्रियासमविहारे च इति यद् उच्यमानं वर्तते, इति यदस्माभिः पठ्यमानं वर्तते, तस्य पठ्यमानस्य एव कश्चन विषयः तत्र इतोपि वक्तव्यः वर्तते। मूले अपि व्याख्यायामपि अतः कथयति। आदौ व्याख्यां पश्यामः। इति शब्दस्तु अभेदान्वये तात्पर्यं ग्राहयति इत्यादि मूले एव लकारार्थप्रक्रियायां स्फुटी भविष्यति। उदाहरणे इति शब्दः प्रयुक्तः, पश्यन्तु अवधानेन। लुनीः लुनीः इति एवम् अयं लुनाति इति। तद्विषये कथयति, नाम इति शब्दस्तु अभेदान्वये तात्पर्यं ग्राहयति। नाम प्रकृते अभेदेन अन्वयः, अन्वयः नाम सम्बन्धः, एवं खलु। नाम लुनीः लुनीः इति यदुच्यमानं वर्तते, अपि च यः तत् कथयन्नस्ति, लुना नाम इत्येवम् अयं लुनाति, तयोः मध्ये तत्र अभेदान्वये, नाम तत्र यः सम्बन्धः वर्तते तस्मिन् सम्बन्धे अभेदः वर्तते, भेदो नास्ति। एतादृशं तात्पर्यं ग्राहयति इति मूले एव, नाम मूले एव वक्ष्यते। क्व लकारार्थप्रक्रियायां स्फुटी भविष्यति। तत्र इतोपि अयं विषयः स्फुटः स्पष्टः भविष्यति। नाम कीदृशस्य अभेदान्वयस्य विषये अत्र उच्यमानं वर्तते, अथवा कयोः मध्ये अयम् अभेदान्वयः उच्यमानः वर्तते इति एषा समग्रापि स्पष्टता अस्माभिः अग्रे लकारार्थप्रकरणे प्राप्स्यते। सम्यक्। तदा कदाचित् इदं यद् पठ्यमानं प्रकरणं वर्तते अस्यापि स्पष्टता भविष्यति। क्रियासमविहारे च इति च यद् वार्तिकम् अस्माभिः पठ्यमानं वर्तते अस्य वार्तिकस्यापि तत्र स्मरणं भवेत्। अस्तु, अग्रे कथयति। तथा च अतिशयितम् एककर्तृकं लवनम् इति फलितोऽर्थः। नाम अभेदान्वयः यदत्र पुरस्क्रियते तदा अत्र आहत्य अयम् अर्थः लुनीः लुनीः इत्येवायं लुनाति इति यदुदाहरणं दत्तं तस्य आहत्य अयम् अर्थः अत्र फलति। कः? नाम अतिशयितम् एककर्तृकं लवनं,
नाम यस्य लवणस्य एकः एव कर्ता वर्तते तादृशं लवणम् इति अर्थः अत्र फलितः भवति। नाम तेन सह यः उपविष्टः वर्तते सः प्रायः लवनं न कुर्वन् अस्ति, सः तु स्थितः अस्ति, परन्तु सोऽपि लवनक्रियायां व्यापारयितव्यः। नाम सः अपि लवनक्रियां कुर्यात्, मया सह अत्र आगच्छेत्, मम साहाय्यं कुर्यात् इत्येतदर्थं तं प्रचोदयन् एषः तथा वदन् अस्ति, लुनीहि लुनीहि। सः लवनं न कुर्वन् अस्ति। अतः एककर्तृकं नाम लवनक्रियायाः कर्ता अत्र एकः एव वर्तते। तादृशं लवनम् अत्र अर्थः ज्ञायते। स च अयम् अर्थः यः फलितो भवति तद्विषये अग्रे वक्ष्यते। नाम लकारार्थप्रकरणे इतोपि स्फुटीभविष्यति इति भावः। समीचीनं। तत्र अग्रे कथयति, तथा च नैव नित्येति नाम मूले अग्रे किमुक्तं वर्तते तत्प्रति इङ्गितं करोति व्याख्याता। नित्येति मूले पश्यन्तु, नित्यवीप्सयोः इति सिद्धे भृशार्थे द्वित्वार्थमिदम् इति। एवं खलु कथयति व्याख्याता अस्याः पङ्क्तेः समन्वयनं कुर्वन् कथयति। नाम नित्यवीप्सयोः इति पौनः पुण्ये द्विर्वचने सिद्धे अपि भृशार्थे द्विर्वचनार्थम् इदं वार्तिकम् इत्यर्थः। नाम भृशार्थे इदं वार्तिकं तत्र आरब्धं वर्तते इति भावः। नित्यवीप्सयोः इत्यनेन एव सिद्ध्यति। कुतः इदं वार्तिकं नाम द्वित्वं तेनैव सिद्ध्यति, तर्हि इदं वार्तिकं कुतः वक्तव्यम् इति चेत् तत्र उक्तं भोः तस्य प्रयोजनमस्ति, एतदर्थमिदं वार्तिकम् उच्यते इति भावः। एवं खलु अग्रे कथयति, नन्वस्य भृशार्थे एव द्विवचनफलकत्वे। अग्रे पुनः अग्रिमा पङ्क्तिः या पठ्यमाना वर्तते तस्याः अवतरणिकात्वेन अथवा तस्याः आरम्भार्थम् अथवा तस्यां प्रवेशार्थं कथयति व्याख्याता। कथयति नन्वस्य भृशार्थे एव द्विर्वचनफलकत्वे। नाम भृशार्थे एव इदं वार्तिकं भवति इति स्पष्टतया ज्ञायते खलु। अतः तादृशद्विर्वचनफलकत्वे भृशे च इत्येव सिद्धे। एवं खलु भृशे च इत्येव तत्र सिद्धं भवति खलु। कथयति नाम किमर्थं क्रियासमविहारे इति एतावत् दीर्घं वार्तिकं कर्तव्यं, भृशे च इत्येव उच्यताम्। कथयति इत्येव सिद्धे क्रियासमविहारे इति व्यर्थम् इत्यत आह। नाम क्रियासमविहारे इति गुरुभूतम् एतावद् वचनं कर्तव्यं वा, न खलु कर्तव्यम्, अपेक्षा नास्ति। एवं किल इत्यत आह किमाह पौनः पुण्ये भीति। मूले पश्यन्तु, पौनः पुण्ये अपि लोटासः समुच्चित्य द्योतकतां लब्धुं वा। एवं किल कोऽर्थः, अर्थात् पौनः पुण्यार्थे लोटलकारेण सह समुच्चयस्य अर्थात् समावेशस्य दर्शनाय अथवा पौनः पुण्यार्थे लोटलकारस्यापि द्वित्वं भवति इति कथनाय अस्य वार्तिकस्य अपेक्षा वर्तते इति भावः। इति मया सरलः अर्थः नैव, अस्य सिद्धान्तस्य वार्तिकं नास्ति, सिद्धान्तः वर्तते। सिद्धान्तपरा एषा पङ्क्तिः वर्तते या मूले उक्ता का, पौनः पुण्ये अपि लोटासः समुच्चित्य द्योतकतां लब्धुं वा इति। एवं खलु व्याख्याता तत्र स्पष्टीकरणं करोति, पश्यन्तु।
कथयति नित्यवीप्सयोः इति पौनः पुण्ये द्विर्वचने सिद्धे अपि भृशार्थे द्विर्वचनार्थमिदं वार्तिकम् इत्यर्थः। इतः नन्वस्य नन्वस्य भृशार्थे एव द्विर्वचनफलकत्वे भृशे च एषापि पङ्क्तिः पठिता। व्यर्थम् इत्यतः एतदनन्तरं पौनः पुण्येऽपि इति या मूले पङ्क्तिः वर्तते तस्याः समन्वयनमग्रे उच्यते। किम् उच्यते? लुनीः इत्यत्र पौनः पुण्ये नाम पुनः पुनः इत्यस्य विषये गम्यमाने लोटो द्विर्वचनस्य च समुच्चयार्थम् इति यावत्। नाम लोटः एव द्विर्वचनं भवतु इति समुच्चयार्थं, नाम तस्य अत्र समुच्चयः भवतु, तादृश अर्थस्य समावेशः अत्र भवतु, एतदर्थम् इदमुक्तम्। अग्रे कथयति अन्यथा लोटा एव पौनः पुण्यस्य द्योतितत्वात् तत्र नित्यवीप्सयोर्द्विवचनस्य प्रवृत्तिर्न स्यात् इत्यर्थः। किमुक्तं? पौनः पुण्ये लोटः द्विर्वचनस्य च इत्यपि उक्तं। तत्र केवलं पौनः पुण्यार्थः एव न, लोटः अपि तत्र द्विर्वचनत्वम् अपेक्षितम्। यदि इदं न उच्येत, नाम इदं वार्तिकं यदि न क्रियेत, तर्हि किं स्यात्? तदेव अन्यथा लोटा एव पौनः पुण्यस्य द्योतितत्वात् तत्र नित्यवीप्सयोः द्विर्वचनस्य प्रवृत्तिर्न स्यात्। नित्यवीप्सयोः इत्यनेन यद्विर्वचनं पूर्वमुक्तं वर्तते, सूचितं वर्तते, तस्य प्रवृत्तिः न स्यात्। लोटः एव द्वित्वं स्यात्। कथयति एवञ्च धातोरेकाचः इति पौनः पुण्ये यङन्ते पापच्यते इत्यादौ न द्विर्वचनम् इत्यन्यत्र विस्तरः। एतेन वार्तिकेन अयमपि सिद्धान्तः ज्ञातः भवति। लुनीः इति वद पापच्यते इत्येवायं पचति अथवा इत्येवायं पापच्यते, एतादृशप्रयोगः न स्यात्, अनिष्टः प्रयोगः न स्यात्। यतः तत्र तु आदौ एव भृशार्थः अथवा पौनः पुण्यार्थः विद्यमानः अस्ति एव खलु। का वा अपेक्षा एवं रीत्या वक्तव्यस्य? एवं किल इति अन्यत्र विस्तरः, नाम इति अयं विषयः अन्यत्र तत्र विस्तरेण उक्तः वर्तते इति भावः। एवं खलु। अग्रे कथयति, अग्रे पुनः वार्तिकमस्ति, परन्तु एतावान् विषयः अत्रैव अस्माभिः स्पष्टीकर्तव्यः। पौनः पुण्येऽपि लोटा सह समुच्चित्य द्योतकतां लब्धुं वा इति अयम् अस्माभिः विस्तरेण व्याख्यातमेव। इदानीम् अग्रे वार्तिकमस्ति कर्मव्यतिहार इति। मूले पश्यन्तु वार्तिकं। कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलम् इति। एतावता क्रियाव्यतिहारविषये अस्माभिः उक्तम्। अधुना कर्मव्यतिहारविषये नैव एतावता क्रियासमविहारविषये उक्तं। क्रियासमविहारः भिन्नः विषयः, कर्मव्यतिहारः इति भिन्नः विषयः, क्रियाव्यतिहारोऽपि भिन्नः विषयः। क्रियासमविहारः, क्रियाव्यतिहारः अथवा कर्मव्यतिहारः, एते सर्वेपि भिन्नाः विषयाः वर्तन्ते। अतः वार्तिकं भवति, पुनः पठामि। कर्मव्यतिहारे सर्वनाम्नः द्वे वाच्ये समासवच्च बहुलम्। एवं खलु। कर्मणः व्यतिहारः कर्मव्यतिहारः, तस्मिन् कर्मव्यतिहारे सप्तम्यन्तं पदं भवति। सर्वनाम्नः इति तदेव पञ्चम्यन्तं भवति। द्वे वाच्ये, द्वे इति तदेव प्रथमाद्विवचनान्तं, वाच्ये इत्यपि प्रथमाद्विवचनान्तं भवति।
समासवच्च बहुलं समासवत् इति अव्ययपदं भवति च इति अपि अव्ययपदं भवति बहुलम् इति प्रथमान्तं भवति एवं किल तर्हि तत्र वार्तिकस्य अर्थः अवगन्तव्यः तदर्थं कथयति नाम वार्तिके विशिष्टः शब्दः यः आगतः तस्य अर्थं बोधयन्नस्ति कथयति क्रियाविनिमयः कर्मव्यतिहारः नाम कर्मव्यतिहारः इत्यस्य अर्थः कः क्रियाविनिमयः कर्मपदेन अत्र क्रिया एव विवक्षिता वर्तते तथा चेत् क्रियाव्यतिहारः कर्मव्यतिहारः इत्यनयोः अर्थसमानता स्यात् कर्म अत्र कर्तुरीप्सिततमं कर्म इत्यत्र विवक्षितं कर्म यत् तन्न कर्म इत्यनेन सामान्या काचित् क्रिया एव विवक्षिता वर्तते अतः एव क्रियाविनिमयः कथयति कर्मव्यतिहारः कोऽर्थः अर्थात् क्रियाविनिमयो नाम कर्मव्यतिहारः इत्यर्थः इति तत्र उच्यमानं वर्तते तेन एवं खलु कथयति तस्मिन् गम्ये सर्वनाम्नः द्वे स्तः नाम तादृशे अर्थे गम्यमाने सर्वनामशब्दः यः वर्तते तस्य द्वित्वं भवति इति भावः एवं खलु क्रियाविनिमयः नाम एकस्मात् पक्षात् या क्रिया जायमाना वर्तते तादृशी वा अथवा तत्सदृशी वा क्रिया अन्यस्मादपि पक्षात् जायमाना वर्तते परस्परं मिथः सः क्रियाव्यतिहारः क्रियाविनिमयः इत्युच्यते क्रियाविनिमयः कर्मव्यतिहारः इत्युच्यते विनिमयः नाम तदेव मिथः व्यवहरणम् अथवा मिथः दानादानं तस्मिन् गम्ये सर्वनाम्नः द्वे स्तः अत्र अवधानं कर्तव्यम् अत्र यस्य कस्यापि शब्दस्य द्वित्वं भवितुं नार्हति सर्वनामशब्दस्य एव अत्र द्वित्वं भवितुम् अर्हति अतः तादृशस्य सर्वनाम्नः द्वे स्तः द्वे भवतः इति भावः कथयति ते च द्विरुक्ते पदे बहुलं समासवदित्यर्थः मूले वार्तिकम् उक्तं खलु समासवच्च बहुलं बहुलं समासवत्वं प्राप्नुतः इति अर्थस्तत्र भवति इति भावः कथयति अत्र बहुलम् इति समासवत् इत्यत्र अन्वेति वार्तिके बहुलम् इति पठितं खलु तत् समासवत् इत्यत्र एव अन्वेति नाम समासवद्भावः प्रकृतेः बहुलं भवति क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचिदन्यदेव इति च बहुलार्थं वयं जानीमः एव एवं खलु अग्रे कथयति द्विर्वचनं तु नित्यमेव नाम द्विर्वचनं तु अत्र भविष्यत्येव नित्यतया भविष्यति समासवद्भावः बहुलं भविष्यति नाम क्वचित् भविष्यति क्वचित् न भविष्यति क्वचित् विकल्पोऽपि भवितुम् अर्हति अथवा क्वचित् अन्यथा अपि भवितुम् अर्हति एवं किल अग्रे कथयति अन्यपरयोरिति इति मूले उदाहृतं वा एवम् मूले अग्रे पङ्क्तिः वर्तते तस्याः अयम् अंशः वर्तते कथयति बहुलग्रहणात् अन्यपरयोर्न समासवत् बहुलग्रहणस्य प्रयोजनमपि कथयन् अस्ति नाम सर्वनामशब्देषु अन्यशब्दोऽपि अन्तर्भवति परशब्दोऽपि अन्तर्भवति वा न वा अतः प्रकृतिबहुलग्रहणसामर्थ्यात् तयोः समासवद्भावः न भवति इति स्मर्तव्यम् अग्रे उदाहरणेषु तस्य नाम अस्य सिद्धान्तस्य महती आवश्यकता भविष्यति
अन्यशब्दः यः वर्तते परशब्दश्च यः वर्तते इत्यनयोः द्वयोः तत्र द्वित्वं न भवति। बहुलं नैव, अन्यपरशब्दयोः बहुलं समासवत्वम् इति। नाम बहुलं भविष्यति। मूले उक्तं खलु बहुलपर्यायात् अन्यपरयोर्न समासवत्। मूले तु साक्षात् न इत्येव उक्तं वर्तते। अन्य अपि च पर इति द्वयोः शब्दयोः कृते न भविष्यति। तदेव कथयति व्याख्यातारं पश्यन्तु। अन्यशब्दपरशब्दयोः बहुलं समासवत्वं मूले तु न इत्येव उक्तं। नाम सः न अर्थः इत्यपि क्वचित् अप्रवृत्तिः इति बहुलार्थं पुरस्कृत्य उक्तः वर्तते मूले इति भावः। अग्रे कथयति इतरशब्दस्य तु नित्यम् एव इत्यर्थः। इतरशब्दः यः वर्तते तस्य तु नित्यतया एव प्रकृते द्वित्वं भवति। नाम अन्यार्थे एव इतरशब्दः अपि प्रयुज्यते खलु। तर्हि यथा अन्यशब्दस्य निषेधः बहुलग्रहणसामर्थ्यात् उच्यमानः वर्तते, तद्वत् इतर इत्यस्यापि निषेधः स्यात् खलु। परन्तु न, तथा न भवति। इतरशब्दस्य तु नित्यमेव तदपि बहुलग्रहणसामर्थ्यात्। अन्य इत्यनेन सह अर्थसाम्यम् अस्ति, तथापि इतरशब्दस्य भवत्येव, नाम समासवत्वं भवत्येव। तदेव मूले उक्तं खलु इतरशब्दस्य तु नित्यं। तादृशः अयमर्थः बहुलग्रहणसामर्थ्यादेव। एवं खलु। कथयति अत एव अन्यशब्दस्य समासवत्वरहितमेव इतरशब्दस्य तत्सहितम् एव उदाहरणं भाष्ये दृश्यते। बहुलग्रहणसामर्थ्यादेव इदं सर्वम्। एवं खलु। नाम अन्यशब्दस्य समासवत्वरहितमेव, नाम तत्र समासवत्वं नास्ति, समासवत्वात् रहितम् एव रूपं तत्र दृश्यते। परन्तु इतरशब्दस्य तु तत्सहितमेव, नाम समासवत्वसहितम् एव उदाहरणं तत्र दृश्यते। प्रकृतेपि अग्रे उदाहरणानि वक्ष्यन्ते, तानि अपि द्रक्ष्यामः, विषयः स्पष्टः भविष्यति। कथयति तथा च परस्परोपपदाच्च इति वार्तिकप्रयोगात्। परस्पर उपपदात् इति वार्तिकमुच्यते। कथयति परशब्दस्यापि समासवत्वाभावः गम्यते इति भावः। नाम क्वचित् परशब्दस्य समासवत्वस्य अभावः अपि गम्यते। परस्परः इत्यत्र समासः नास्ति। समासः यदि स्यात् तर्हि परपरः इत्येव वक्तव्यं स्यात्, वा न वा? अतः तदिदं सर्वं बहुलग्रहणसामर्थ्यात्, नाम क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः। कथयति एवञ्च क्रियासमभिहारे अन्यशब्दस्य परशब्दस्य च, क्रियासमभिहारे सति अन्यशब्दः यः वर्तते परशब्दः च यः वर्तते तस्य नित्यं द्विर्वचनम्। एवं खलु। क्रियासमव्यवहारे तु द्विर्वचनं। द्विरुक्तयोस्तु समासत्वं बहुलं। क्रियासमव्यवहारे इदं कथयन्नस्ति व्याख्यातः, परन्तु कर्मव्यतिहारार्थे अथवा तद् क्रियाविनिमयार्थे, कर्मव्यतिहारः नाम क्रियाविनिमयार्थ इत्युक्तं खलु। तादृश अर्थे गम्यमाने तु बहुलग्रहणात् अन्यपरयोः न समासवत्वम् इति। द्वित्वं तु भवितुमर्हति, अपि च अत्र द्वित्वविषये उक्तं वर्तते। कथयति खलु एवञ्च क्रियासमविहारे अन्यशब्दस्य परशब्दस्य च नित्यं द्वित्वं। परन्तु अत्र समव्यवहारे इति न वक्तव्यं खलु इति मम भाति। क्रियासमव्यवहारविषयस्तु सम्पन्नः। प्रकृते किमुच्यते क्रियाविनिमयः
क्रियाविनिमयार्थे अथवा कर्मव्यतिहारे इति वा वक्तव्यम् इति मम भाति। यत् क्रिया समविहारविषयः तु पूर्वं सम्पन्नः इति चिन्तयामि। अपि च एवञ्च इति उक्त्वा कथयन् अस्ति। तर्हि एवञ्च नाम एतावता विवरणं यद् स्थापितम् अथवा यद् विवरणम् अस्माभिः पठितं तत् किन्निमित्तीकृत्य, कस्मिन् अर्थे? तत्र कर्मव्यतिहारार्थे खलु एषा चर्चा क्रियमाणा वर्तते। अस्तु, पठामः अग्रे। एवञ्च क्रियासमविहारे अर्थात् अहं चिन्तयामि कर्मव्यतिहारे अन्यशब्दस्य परशब्दस्य च नित्यं द्विर्वचनं नैव, सम्यगेव उक्तं, सम्यगेव उक्तं, दोषः नास्ति। नित्यं द्विर्वचनम् इति उक्तं। प्रकृते तु बहुलं द्विर्वचनं, समासत्वं च समासवत्वं च। प्रकृते नाम कर्मव्यतिहारे। एतावता कर्मव्यतिहारे चर्चा कृता अस्माभिः, बहुलग्रहणात् एतद् भविष्यति तद् भविष्यति इत्यादिकं। परन्तु तत्र क्रियासमविहारे तु नित्यतया एव तर्हि अन्यशब्दस्य परशब्दस्य च भविष्यति। क्रियासमविहारार्थः भिन्नः, कर्मव्यतिहारः च अर्थः भिन्नः। कर्मव्यतिहारस्तु क्रियाविनिमयः इति उच्यते। क्रियासमविहारश्च भिन्नः अर्थः, स च अस्माभिः तत्र पूर्वं पठितः, प्राक्तनवार्तिकेन पठितः, एवं खलु। अथ पङ्क्तिः युज्यते, स्पष्टता जाता अधुना। अग्रे कथयति द्विरुक्तयोस्तु समासवत्वं बहुलम् इति। एवं खलु, नाम द्विः यौ उक्तौ एतौ तयोः समासवत्वं बहुलं, नाम बहुलशब्दात् बहुलं पुरस्कृत्य भविष्यति। तत्रापि कर्मव्यतिहारार्थे इत्यपि स्मर्तव्यम्। एवं किल। ततः कथयति इतरशब्दस्य तु तदुभयमपि नित्यम्। अपि च पुनः पश्यन्तु, गतपङ्क्तौ द्विरुक्तयोस्तु समासवत्वं बहुलम् इत्यत्रापि तत्र विशेषण अर्थं न उक्तवान्, नाम क्रियासमविहारे वा अथवा कर्मव्यतिहारे वा इति चेत् इतः अपि प्राक्तनीं पङ्क्तिं पश्यामः तर्हि तत्र उक्तं वर्तते एवञ्च क्रियासमविहारे अन्यशब्दस्य परशब्दस्य नित्यं द्विर्वचनम् इत्युक्तम्। तयोः द्वयोः उक्तयोः नाम क्रियासमविहारे नित्यतया ययोः द्वित्वम् उक्तं वर्तते, तयोः समासवत्वं तु बहुलं। तर्हि अत्रत्य बहुलग्रहणसामर्थ्येन क्रियासमविहारार्थे अपि तयोः समासवत्वं बहुलं प्रतिपाद्यते इति मम भाति। अन्यथा कर्मव्यतिहारे तु बहुलत्वम् अस्ति एव, तत्र तु बहुलत्वेन प्रवृत्तिरस्ति एव इति तु स्पष्टतया वार्तिकेन एव उक्तं वर्तते। समासवच्च बहुलं, नाम समासवद्भावः अत्र बहुलत्वेन प्रवर्तते इति भावः। एवं खलु। अतः अग्रे कथयति इतरशब्दस्य तु तदुभयमपि इति नित्यं। तदुभयं नाम किं? द्वित्वमपि समासवत्वमपि। तत्तु तस्य नित्यतया प्रवर्तते इति भावः। तत्रापि नित्यता कुतः? तदेव बहुलग्रहणसामर्थ्यादेव खलु। क्वचित् प्रवृत्तिः भवति, क्वचित् अप्रवृत्तिः भवति, तावदेव। अग्रे कथयति एतत्त्रयव्यतिरिक्तसर्वनामशब्दस्य तु नेदं द्वित्वं बहुलग्रहणादिति स्थितिः। एतत्त्रयव्यतिरिक्तसर्वनामशब्दस्य तु, एतत्त्रयव्यतिरिक्तं नाम किं? क्रियासमविहारार्थः, कर्मव्यतिहारार्थः, समासवत्वञ्च। नैव इदमपि असङ्गतम्। अन्यशब्दः, परशब्दः, इतरशब्दश्च। मूले उक्तं खलु बहुलग्रहणात् अन्यपरयोर्न समासवत् इतरशब्दस्य तु नित्यं। तर्हि अन्य पर इतर कथयति इतर नाम व्यतिकर्मसर्वनामशब्दस्य, क्षन्तव्यः, एतत्त्रयव्यतिरिक्तसर्वनामशब्दस्य नाम अन्यपर
इतर एतान् त्रीन् शब्दान् विहाय अन्ये ये त्रयः शब्दाः वर्तन्ते तेषां तु अथवा अन्यः कोऽपि सर्वनामशब्दः वर्तते तस्य तु नेदं द्वित्वं बहुलग्रहणादिति स्थितिः। तस्य अन्यस्य तु अत्र एतादृशं द्वित्वं न भवति। कुतः? बहुलग्रहणसामर्थ्यात् इत्यतः। एवं खलु इति स्थितिः। एवं रीत्या तत्र उच्यते। सम्यक्। प्रकृते यानि उदाहरणानि सम्भवन्ति तानि उदाहरणानि अग्रिमं वार्तिकं दृष्ट्वा एव अस्माभिः तदेव वार्तिकस्य अवगमनं कृत्वा एव अस्माभिः तत्र अवगमनं कर्तुं शक्यते। नाम अस्य वार्तिकस्य उदाहरणानि अग्रिमवार्तिकस्य कथनानन्तरं प्रदत्तानि वर्तन्ते। अस्य वार्तिकस्य नाम कस्य वार्तिकस्य? कर्मव्यतिहारे सर्वनाम्नौ द्वे वाच्ये समासवच्च पूर्वं समासवच्च बहुलम् इति अस्य वार्तिकस्य यानि उदाहरणानि तदेव अन्योन्यस्मै ददाति, अन्योन्येन कृतम्, अन्योन्यम्, अन्योन्यौ इत्यादीनि यानि उदाहरणानि यच्छति तानि उदाहरणानि असमासवद्भावे पूर्वपदस्थस्य सुपः सुर्वक्तव्यः इति वार्तिकस्य पठनसमनन्तरं मूले एव प्रदास्यन्ते इति। नाम तत्रैव वयम् एतानि उदाहरणानि अपि द्रक्ष्यामः इति भावः। एवं किल। अग्रे किं कथयति पश्यामः। अग्रेपि अत्र किञ्चन वार्तिकमेव वर्तते। तच्च एवं तद् वार्तिकं भवति एवम् असमासवद्भावे पूर्वपदस्य सुपः सुर्वक्तव्यः इति। नाम असमासवद्भावः यदा भवति तदा पूर्वपदस्य नाम पूर्वपदं यद् वर्तते तस्य च यः सुप् वर्तते तस्य सुपः सुर् वक्तव्यः। नाम तस्य सुपः स्थाने सु इति आदेशः वक्तव्यः इति भावः। एवं किल। इदानीं सुप् प्रत्ययः नाम सु इत्येव न। सुप् प्रत्यये तु तत्र एकविंशतिः प्रत्ययाः भवन्ति। एकविंशतेः प्रत्ययानां तत्र समावेशः भवति। एवं किल। अतः प्रकृते पूर्वपदस्य यत्किमपि सुप् वर्तते तस्य स्थाने सु इति वक्तव्यः इति भावः असमासवद्भावे सति। कथयति व्याख्याता अग्रे इदम् अन्यपरशब्दयोरेव। यतः असमासवद्भावः केषाम् उक्तः? अन्यशब्दस्य उक्तः, परशब्दस्य च उक्तः। कदा उक्तः? बहुलग्रहणसामर्थ्यात् कर्मव्यतिहारे गम्यमाने उक्तः। एवं खलु। अतः अन्यपरशब्दयोः एव इदं विधानं भवति। किम्? असमासवद्भावे पूर्वपदस्थस्य सुपः सुः उच्यते इति। कथयति इतरशब्दस्य समासवत्वस्य एव उक्तत्वात्। इतरशब्दः यः वर्तते तस्य तु समासवत्वम् एव भवति। समासवत्वस्य एव तत्र कथनं कृतं वर्तते। उक्तं खलु पूर्वं बहुलग्रहणात् अन्यपरयोर्न समासवत् इतरशब्दस्य तु नित्यम् इतरशब्दस्य तु नित्यत्वं भवति। तर्हि समासे अयं विषयः नास्ति। इतरशब्दस्य तु समासः भवति वा न वा? अन्यपर इत्यनयोः शब्दयोः समासवत्वं न भवति वार्ति तत्र अस्माभिः पठितं बहुलग्रहणात्। एवं खलु। असमासवद्भावे एव च पूर्वपदस्य सुपः सुर् भवति। यः कोऽपि वा सुप् तत्र स्यात्। समासः तत्र न भवति, असमासवद्भावः भवति तावदेव।
कथयति सुपः सुरिति नाम वार्तिकस्य एव अर्थं बोधयन् अस्ति। सुपः सुः वक्तव्यः इति कथयति। सुबिति प्रत्याहारः तदुक्तमेव खलु। सप्तानामपि विभक्तीनां पूर्वपदस्थानां प्रथमैकवचनं सु इति आदेशः वाच्यः इत्यर्थः। सुप्रत्याहारे सप्त अपि विभक्तयः अन्तर्भवन्ति किल। अतः सप्तानामपि विभक्तीनां पूर्वपदे यदि तिष्ठन्ति ताः विभक्तयः तर्हि प्रथमा एकवचनं सुप्रत्ययः नाम प्रथमाविभक्तेः एकवचनं सुप्रत्ययः इति यः भवति सः आदेशः वक्तव्यः इति अर्थः। अग्रे उच्यते इदं द्वित्वादिविधानं प्रथमा एकवचनमात्रविषयम् इति केचन कथयन्ति इदं द्वित्वादिविधानं सर्वमपि प्रथमाविभक्तेः एकवचने एव प्रवर्तते इति कथयति। तदेतद् भाष्यविरुद्धं तथा न भवति। तदिदं भाष्यविरुद्धं वर्तते, भाष्ये नोक्तं वर्तते। कुतः कथयति भाष्ये द्वितीयादिविभक्तेः उदाहृतत्वात् नाम भाष्ये तु द्वितीयाविभक्तोऽपि उदाहरणं दृश्यते, ततोपि अन्यासु विभक्तिषु अपि तत्र उदाहरणं दृश्यते इति अभिप्रेत्य द्वितीयादिविभक्तीः उदाहरति अर्थात् द्वितीयादिविभक्तेः एव उदाहरणम् आदाय तत्र प्रस्तौति इति भावः। किम् अन्योन्यं विप्रा नमन्ति इत्यादि मूले पश्यन्तु। अन्योन्यं विप्राः नमन्ति नाम वस्तुतः कथं प्रकृते अर्थः कः इति चेत् तदेव उच्यते। इह अन्यम् अन्यौ इत्यादीनां द्वित्वे पूर्ववत् सुपः सुः एवं खलु। नाम पूर्ववत् सुपः सु नाम पूर्ववत् नाम इतः पूर्वं कः सुपः क्व सुपः सु आदेशः कृतः वर्तते। आमाम् अस्तु अस्तु अस्तु। अन्योन्यम् इत्यस्मिन् विषये कथयति एषः खलु अन्योन्यं विप्राः नमन्ति। आं मूले अस्ति खलु उदाहरणं। प्रथमतया मूले इदमेव उदाहरणं दत्तं। तर्हि पूर्ववत् इति किम् उच्यते तेन व्याख्यात्र पश्यन्तु किं कथयति। इह अन्यम् अन्यौ इत्यादीनां द्वित्वे नाम अन्योन्यम् इत्यत्र वा अन्योन्यौ इत्यत्र वा अन्योन्यान् इत्यत्र वा अन्योन्येन इत्यत्र वा अन्योन्यस्मै इत्यत्र वा यानि उदाहरणानि मूले प्रदत्तानि एव वर्तन्ते। इत्यादीनां द्वित्वे पूर्ववत् सुपः सुः। वस्तुतः पूर्ववत् नाम इतः पूर्वं क्व सुपः सुकृतः भवता यत्र पूर्ववत् इति कथयन्नस्ति भवान्। अतः अत्र पूर्वसुपः सुः इति वक्तव्यम् अथवा तदेव पूर्वपदस्थस्य सुपः सुः इति वा वक्तव्यम् इति चिन्तयामि अहम्। अस्तु, कदाचित् इदं सम्यगपि स्यात्। अग्रिमविवरणं यद् वर्तते तस्य विवरणस्य पठनोत्तरं कदाचित् इतोपि अत्र स्पष्टता स्यात्। सम्यक्। नाम यानि उदाहरणानि प्रदत्तानि तानि एकवारं पश्यामः। अन्योन्यं विप्राः नमन्ति नाम अन्यम् अन्यं कर्मव्यतिहारः वर्तते। अत्र कर्मव्यतिहारः नाम क्रियाविनिमयः। एके विप्राः अपरान् विपरान् नमन्ति, ते अपरे च विप्राः एकान् विप्रान् नमन्ति। अन्योन्यं परस्परं नमन्ति इति भावः नाम प्रणामं कुर्वन्ति, नमनं कुर्वन्ति। तर्हि अत्र पश्यन्तु अन्यम् अन्यं तर्हि अन्यम् इत्यत्र पूर्वपदं यद् वर्तते अन्यम् इति
प्रथमतया अन्यं यद् श्रूयते द्वित्वे अस्मिन् तत्र यः अम् इति प्रत्ययः वर्तते तस्य अम् स्थाने सु इत्येव भवति। अन्यसु अन्यं तस्य रुत्वम्, अन्यरु अन्यं तस्य उत्वम्, अन्य उ अन्यं गुणः अन्यो अन्यं। ततः एङ्गः पदान्तादति इत्यनेन पूर्वरूपं भवति अन्योन्यं, यथा शिवोर्च्यः इति तद्वदत्रापि। परन्तु प्रकृते अन्योन्यं नाम पूर्व अन्य इत्यस्य द्वितीयार्थः एव। तत्र तु अमः स्थाने सु विहितः। सम्यक्। किञ्च समासः अपि अत्र नास्ति। यतोहि किमुक्तम्, असमासवद्भावे, समासवद्भावः नास्ति अत्र। असमासवद्भावे पूर्वपदस्य सुपः सुरु वक्तव्यः इत्यपि अत्र स्मर्तव्यम्। एवं किल। एवमेव तत्र अन्योन्यौ अन्यौ अन्यौ नमतः। तत्र अन्यौ इति पूर्वपदे वस्तुतः प्रथमाविभक्तेः द्वितीयाविभक्तेः द्विवचनम् अस्ति, अथवा प्रथमाविभक्तेः द्विवचनमपि स्यात्। परन्तु कः सः औ, तस्य स्थाने सु इति आदेशः भवति एतेन वार्तिकेन। यतोहि सः औ अपि सुब एव किल। अतः एवं खलु। अग्रे कथयति। नाम अग्रे उदाहरणं पश्यन्तु। अन्योन्यान्, तर्हि बहुवचने अपि अन्यान् अन्यान् इति भवति वस्तुतः तत्र। परन्तु एतादृशद्वित्वे सति तत्र पूर्वपदस्य यः सुप् अस्ति तस्य स्थाने सु, असमासवद्भावः च अत्र वर्तते। संहितया एतानि पदानि लिखितानि वर्तन्ते। अन्योन्यम्, अन्योन्यौ, अन्योन्यान्। यद्यपि समासः अत्र नास्ति इति चिन्तनीयं, द्वित्वं तु अस्ति। कर्मव्यतिहारे गम्यमाने, कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलं, बहुलग्रहणसामर्थ्यात् अन्य पर इत्यनयोः न भवति समासवद्भावः, तद्बुद्धौ स्थापनीयम्। इतरशब्दस्य तु नित्यतया भवति, अतः तत्र सुपः सुरपि न भवति इति सः नियमः बुद्धौ स्थापनीयः। तत् स्वीकृत्य एव अग्रे गन्तव्यम्। एवं खलु। एवमेव अन्योन्येन इति वर्तते तत्र। वस्तुतः अन्येन अन्येन इति भवति, परन्तु कर्मव्यतिहारे गम्यमाने प्रथमः अन्येन इति यः वर्तते तत्र टा स्थाने सु इति आदेशः भवति। अन्या प्रक्रिया पूर्ववत्। अन्योन्येन द्वितीयस्य यः टा वर्तते अथवा द्वितीयस्य या विभक्तिः वर्तते तस्य स्थाने तु सुः इति न भवति, प्रथमस्य एव स्थाने उक्तं वर्तते। अतः तत्रापि अवधानं कर्तव्यम्। एवमेव अन्योन्यस्मै दत्तम्, अन्योन्येन कृतम्, अन्योन्यान् इति तत्र अन्योन्यान् पश्यन्ति, अन्योन्यौ पश्यतः अथवा अन्योन्यं विप्राः नमन्ति। नाम सर्वत्र काचित् क्रिया प्रसङ्गानुरोधेन अस्माभिः अध्याहर्तुं शक्या इति भावः। सम्यक्। अन्योन्यस्मै, तर्हि अन्यस्मै अन्यस्मै इत्यत्र कर्मव्यतिहारे गम्यमाने तदेव। नाम असमासवद्भावः च यदि अस्ति तर्हि पूर्वम् अन्यस्मै इत्यत्र स्मै अथवा ङे इति भवति मूलतः। तस्य ङे इत्यस्य स्थाने तत्र सु इति आदेशः क्रियते। तस्य ऋत्वम् उत्वम् इत्यादिकं विधाय अन्योन्यस्मै इति सिद्ध्यति। सम्यक्। व्याख्याता कथयति, प्रथम एकवचनस्य इदं द्वित्वादि इत्येतत् न कविसम्मतम् इत्याह। नाम केचन प्रथम एकवचनस्य एव इदम् एवकारः यदा कैश्चित् उच्यते अत्र, पूर्वमुक्तं खलु इदं द्वित्वादिविधानं प्रथमैकवचनमात्रविषयम् इति केचित् यद् कथयन्ति तन्न युज्यते इति भावः। एवं किल।
तत्र उक्तं प्रथमैकवचनस्य एव इदं द्वित्वादि इत्येतद् न कविसम्मतं, न कविनामपि इदं सम्मतं नास्ति। कुतः? धैर्येण ते प्रयोगं प्रथमां विभक्तिम् अतिक्राम्यापि कुर्वन्ति। कथम्? अन्योन्येषाम् इत्यादि मूले पश्यन्तु। अन्योन्येषां नाम अन्येषां तत्र पूर्वपदम् अन्येषाम् इति वर्तते। तस्य अन्येषाम् इत्यस्य आमः सु इति आदेशः कृतः दृश्यते। अन्योन्येषां पुष्करैः पुष्करैः आमृशन्तः एवमस्ति विग्रहः। अन्योन्येषां पुष्करैः आमृशन्तः, पुष्करैरामृशन्तः इति माघः। नाम माघेन एवं प्रयुक्तं वर्तते। कवयः अपि प्रथमा एकवचनान्तः एव अयं विषयः इति न मन्वते। इत्यस्ति विशेषः। अग्रे कथयति, एवं परस्परं, मूले पश्यन्तु, एवं परस्परं परशब्दविषये अपि एवमेव अवगन्तव्यम्। कथयति, परस्परम् इत्यत्र विसर्गस्य सत्त्वापवादम् उपध्मानीयम् आशङ्क्य आह। सत्त्वापवादम् उपध्मानीयम् अस्माभिः पूर्वं पठितम् अस्ति खलु सन्धिप्रकरणे। तदाशङ्क्य आह नाम तदाशङ्क्य कथयति। कस्कादौ इत्यादि मूले पश्यन्तु। अत्र कस्कादित्वाद् विसर्गस्य सः, नाम अत्र यः विसर्गः लभ्यते तस्य विसर्गस्य स्थाने कस्कादिगणपठितत्वात् स इति आदेशः भवति, सत्त्वं भवति इति भावः। अतः परस्परम् इति रूपं सिद्धं भवति। समासवद्भावः तु न इति उक्तमेव खलु। अग्रे कथयति, इतरेतरम् इतरेतरेण इत्यादि कथयति। इतर इतरौ, इतरः इतरौ इत्यादीनां द्वित्वे समासवत्वात् नाम समासवत्वं वर्तते। सुपोर्लुकि समुदायात् पुनः सुबुत्पत्तिरिति भावः। नाम समुदायात् पुनः अत्र सुबुत्पत्तिः भवति इति। समासवत्वमपि वर्तते। इतरशब्दस्य तु नित्यतया समासवत्वं भवति। तदिदं सर्वमपि तदेव समासवच्च बहुलं, बहुलग्रहणसामर्थ्यात् भवति। इतरः इतरः इतरौ इतरौ इत्यादीनाम् इति भावः अस्ति व्याख्यातुः अत्र कथनस्य। इतरः इतरौ इत्यादीनां द्वित्वे नाम द्वित्वं यदा क्रियते समासवत्वात् नाम समासवत्वं वर्तते एव। कर्मधारयोद्भावः खलु उक्तः वर्तते, परन्तु प्रकृते वार्तिके तु कर्मधारयोद्भावः इति नोक्तं वर्तते। सामान्येन समासवद्भावः इत्येव उक्तं वर्तते। समासवत्वात् सुपोर्लुकि नाम सुपोः लुक् भवति। समुदायात् पुनः सुबुत्पत्तिरिति भावः। अतः इतरेतरम् अथवा इतरेतरेण, इतरेतरौ इति वा तत्र प्रयोगः कर्तव्यः। किञ्च प्रकृते समासवद्भावः वर्तते। अतः पूर्वस्य सुः इति यः आदेशः भवति तस्यापि प्रसङ्गः नास्ति। कुतः? असमासवद्भावे एव तदुक्तम्। अत्र तु समासवद्भावः अस्त्येव। समीचीनम् इति कश्चन विशेषः अनयोः वार्तिकयोः भवति। कयोः? कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलम् अपि च बहुलग्रहणात् अन्यपरयोर्न समासवत्। नैव द्वितीयं वार्तिकम् असमासवद्भावे पूर्वपदस्थस्य सुपः सुर्वक्तव्यः इत्यनयोः। द्वितीयं यद् वार्तिकं वर्तते असमासवद्भावे पूर्वपदस्य सुपः सुर्वक्तव्यः, तस्य विषयः अत्र अग्रे अपि अनुवृत्तः भविष्यति। गतवार्तिकस्यापि नाम कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलं नाम क्वचित् इतोपि नियमनम् अग्रिमवार्तिकेन उच्यमानं वर्तते। तदपि अस्माभिः पठनीयम्। एवं खलु।
तर्हि वर्तते, इङ्गितं करोति वार्तिकं प्रति। किं कथयति पश्यन्तु। स्त्रीनपुंसकयोरिति मूले पश्यन्तु। स्त्रीनपुंसकयोः उत्तरपदस्थायाः विभक्तेः आम् भावो वा वक्तव्यः इति। नाम स्त्रीलिङ्गे नपुंसकलिङ्गे च नाम स्त्रीनपुंसकयोः इति षष्ठ्यन्तं भवति। उत्तरपदस्थायाः, उत्तरपदे तिष्ठति या सा उत्तरपदस्था, तस्याः उत्तरपदस्थायाः विभक्तेः षष्ठ्यन्तं भवति। इदमपि आम् भावः नाम आम् इति आदेशः वा वक्तव्यः, विकल्पेन वक्तव्यः इति वार्तिकस्य पदच्छेदः। अर्थं कथयति व्याख्याता, पश्यन्तु। स्त्रीनपुंसकयोः विद्यमानानाम् अन्यपरेतरपदानां कर्मव्यतिहारे द्वित्वे उत्तरपदस्थविभक्तेः आम् इति आदेशः बहुलं वक्तव्यः इत्यर्थः। यद्यपि त्रयाणां विशेषेण परिगणनं कृतवान् एषः कः व्याख्याता। अन्य पर इतर एतावता च अस्माभिः यानि उदाहरणानि दृष्टानि तानि अन्यपर इतर इति एतानि आदाय तत्र दृष्टानि वर्तन्ते बहुलग्रहणसामर्थ्यात्। यद्यपि प्रथमवार्तिके अत्र कर्मव्यतिहारे सर्वनाम्नोदये वाच्ये समासवच्च बहुलं तत्र सर्वनाम्नः इत्युक्तं। सर्वनामसु अपि अन्यशब्दः, परशब्दः, इतरशब्दः एते त्रयः एव ग्राह्याः इति नास्ति, परन्तु तेषु केचन विशेषाः दृश्यन्ते बहुलग्रहणसामर्थ्यात्। तदत्र उच्यमानं वर्तते, तदपि अत्र बुद्धौ अस्माभिः स्थापनीयम्। सम्यक्। आम्, तर्हि वार्तिकस्य अस्य अर्थः दृष्टः। नाम इदानीं पूर्वं तु किमुक्तं, पूर्वपदस्य पूर्वपदस्थस्य सुपः स्थाने सुः भवति। अधुना किमुच्यमानं वर्तते, इदानीं तु तदेव उत्तरपदस्था या विभक्तिः अथवा उत्तरपदस्थः यः सुपुः तस्य स्थाने आम् इति भवति, आम् इति आदेशः भवति। विकल्पेन च भवति इत्यपि स्मर्तव्यम्। सम्यक्। कथयति, उदाहरणं स्वीकरोति व्याख्याता, इङ्गितं करोति। अन्योन्याम् इत्यादि। मूले पश्यन्तु। अन्योन्याम्, अन्योन्यम्। अन्योन्याम् इति स्त्रीलिङ्गस्य उदाहरणं दत्तं मूले, अन्योन्यमिति नपुंसकलिङ्गस्य च उदाहरणं प्रदत्तं वर्तते। सम्यक्। कथयति, अन्योन्याम् अन्योन्यं वा इमे ब्राह्मण्यौ कुले वा। नाम एकेनैव वाक्येन उदाहरणद्वयमपि कथयन् अस्ति। अन्योन्यम् इमे ब्राह्मण्यौ, नैव, अन्योन्याम् इमे द्वे ब्राह्मण्यौ, अन्योन्यं वा इमे द्वे कुले। एवं रीत्या अत्र वाक्यद्वयं विभज्य अवगन्तव्यं। भोजयतः नाम भोजनं कारयतः। एवमेव परस्परां परस्परम् इत्यपि अस्ति खलु मूले। कथयति, परस्परां परस्परं वा इमे ब्राह्मण्यौ कुले वा भोजयतः। एवमेव तत्र मूले इतरेतराम् इतरेतरम् इति वर्तते खलु। अतः तत्रापि कथयति, आम्, इतरेतराम् इतरेतरं वा इमे ब्राह्मण्यौ कुले वा भोजयतः इत्यन्वयः। यतोहि मूले अपि एकेन वाक्येन एव सर्वाणि उदाहरणानि प्रदत्तानि वर्तन्ते। पश्यन्तु, अन्योन्यम् अन्योन्याम् अन्योन्यम् परस्परां परस्परम् इतरेतराम् इतरेतरं वा इमे ब्राह्मण्यौ कुले वा भोजयतः इति। एवं रीत्या अन्वयः वर्तते। तर्हि अत्र सर्वत्र पश्यन्तः स्मः वयं यत् उत्तरविभक्तिः नाम उत्तरपदम् उत्तरतः यद् वर्तते, उत्तरपदं यद् वर्तते तत्र या विभक्तिः वर्तते तस्याः स्थाने आम् इति भावः जातः वर्तते। अतः विकल्पेन च सः आम् भावः तत्र भवति इति उच्यते। सम्यक्। इतः अग्रे अत्र व्याख्यायाम् इतोपि सन्ति विशेषाः। एतानि उदाहरणानि च संस्मरन्तः
व्याख्यागतांश्च विशेषान् वयम् अग्रिमे पाठे अत्र द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च वैयाकरणसिद्धान्तकौमुद्याः द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।